नमस्कार महोदय। ॐ ॐ सहना भवतु ॐ सहनौ सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। वन्दे वाणी विनायक उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय संस्कृत संभाषण कक्षाणां माध्यमेन प्रेरणा सत्रं समाचर्यते। सर्वविदितमेव अस्मद् ऋषि परंपरा यत् कस्यचिदपि कार्यक्रमस्य शुभारम्भे तावत् आदौ मंगलाचरणं भवति। अतः स्वकीय परंपरायाः निर्वहणार्थं यत् अस्माकं परंपरा अस्ति तां निर्वहणार्थं वैदिक मंगलाचरणार्थम् अहम् अमित पाठक महोदयं निवेदयामि। हरि ओम। हरि ओम। हरि ओम ध्वनि महोदय, ध्वनि गच्छति वा मम? आं महोदय। अस्तु। हरि ओम महोदय। हाँ, तो सरस्वती मंगला वैदिक मंगलाचरणार्थम् अहं सर्वेश पाठक महोदय वैदिक मंगलाचरणं प्रस्तौतु इति। आं महोदय। ॐ गणनाथ सरस्वती शुक्रवे पञ्चेतांश स्मरे नित्यं वेदवाणीं प्रवर्तेः। श्रीगणेशाय नमः, श्रीसरस्वत्यै नमः, श्रीवेदपुरुषाय नमः। हरिः ॐ। ॐ स्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातुः। रेखादशवा मारुतः पिष्णिमातरः स्वभङ्ग्यवानो विदधते खुजग्मयः अग्निजिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसागमन्ये। ॐ भद्रं कर्णेभ्यः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैर्दुष्टवागुंशस्तनो बिर्व्यसेमहि देवहितं यदायुः शरदोन्नन्ति देवा यत्रा नश्चक्राजरसन्तानो नाम्मा पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिकतायुग्रन्तोः आदितिर्माता सविता सपुत्र विश्वे देवा आदितेः पञ्चजना आदित्यजातमादितिर्। हरिः ओम। धन्यवादाः महोदयः। भवान् वैदिक मंगलाचरणं कृत्वा कार्यक्रमस्य आरम्भः कृतवान्। अस्मिन् एव क्रमे सरस्वती वन्दनार्थम् अहं श्रेया महोदयाम् आह्वयामि। श्रेया महोदया। आं महोदय, सर्वेभ्यो नमो नमः। जी, सरस्वती वंदना करोतु। हाँ महोदय। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रावृता, या वीणाकरदण्डमण्डितकरा,
या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभृतिभिः देवैः सदा वन्दिता क्षमा पातु सरस्वती भगवती निःशेषजाढ्यापः शुक्लां ब्रह्मविचार्यशारपरमा आद्यां जगद्व्यापिनीं क्रीडापुस्तकधारिणीम् अभयदाम् जाढ्यान्धिकारापहा अस्तिकां विदधितं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदां विद्याप्रदां शारदां मातुः नमनं कृतवत्यै महोदयाय धन्यवादः। अस्मिन् एव क्रमे संस्थानगीतिकायै सीता महोदयाम् आह्वयामि। सीता महोदया। हरि ओम्। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं संवत् कविकुलकलं ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनय श्रुतं संस्थानमेत जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारगं भवभूति पञ्चम वेद भारत भाव भवन चंदिरम कवि कालिदास कला कलापं दर्शयत् कवि संस्कृतं संस्थानमेत जयतु भुवि उत्तर प्रदेश जमद्भुतम् विकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपत्तसंजार्चकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मनीलमलौकिकम् उत भावितम् संस्थानमेत जयतु भुवि उत्तर प्रदेश जमद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्रवैभव रक्षकम् निद्रानिमीलित चक्षुषां श्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकम् जयतु भुवि उत्तर प्रदेश जमद्भुतम् उत्तर प्रदेश जमद्भुतम्। हरि ओम्। संस्थानमेतज्जयत भुवि उत्तर प्रदेश अजमद्भुतम्। धन्यवादाः महोदयाय, बहु उत्तम रीत्या सुमधुरवाण्या गीतवत्ते महोदयाय पुनरेकवारं धन्यवादाः। धन्यवादः। अस्मिन् एव क्रमे अतिथिः देवो भव इति शास्त्रवचनम् तेः वाग्पुष्पैः आतिथ्यं कर्तुं स्वागत गीताय
रहमती महोदयां निवेदयामि। रहमती महोदया स्वागत गीतं प्रस्तौतु इति। सर्वेभ्यो नमो नमः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरोर्गिर्वाणि भाषायां त्वदीयं स्वागतं कुर्मः। गुरोर्गिर्वाणि भाषायां त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मे ततीयं मङ्गलमयी बेला। दिनं नो धन्यतं मे ततीयं मङ्गलमयी बेला। न कि वयं यद्बालिकायेते त्वदीयं स्वागतं कुर्मः। वयं यद्बालिकायेते त्वदीयं स्वागतं कुर्मः। भावना भक्ति न काचित् साधना शक्ति। न काचित् भावना भक्ति न काचित् साधना शक्ति। परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। परं श्रद्धासुलिभिः त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन्निवेदनमेतदेवैकम्। किमधिकं ब्रूमहे श्रीमन्निवेदनमेतदेवैकम्। न बाला विस्मृतिं स्वागतं कुर्मः। न बाला विस्मृतिं नेया त्वदीयं स्वागतं कुर्मः। न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं। न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं। न पुष्पं चन्दनं श्रीमन्त्वदीयं स्वागतं कुर्मः। न पुष्पं चन्दनं श्रीमन्त्वदीयं स्वागतं कुर्मः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। नमो नमः सर्वेभ्यो। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। बहुत्तम रीत्या सुमधुरवर्णे गीतवत्ते महोदय धन्यवादः। अस्मिन् एव क्रमे समागतानाम् अतिथीनां परिचयाय वाचिकम् अभिनन्दनं वृत्तिकथनाय कर्तुं च संस्थानस्य प्रशिक्षिका मीना कुमारी महोदयां निवेदयामि। महोदया आतिथ्याः परिचय। मीना महोदया। धन्यवादाः। वागार्थाविव सम्प्रौक्तौ वागार्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अद्य
ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन बौद्धिक सत्र कार्यक्रमाः आयोज्यते। अस्मिन् सत्रे अहं भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यस्य विषयः यत् अद्य अस्मत् डॉक्टर नवीन जशोलाः महोदयाः समुपस्थिताः सन्ति। एते महोदयाः आयुर्वेदिक चिकित्सा महाविद्यालये आयुर्वेद संहिता सिद्धान्तस्य सह आचार्याः सन्ति तथा च संस्कृत भारती देहरादूनस्य उत्तराखण्डे स्थितं संस्कृत भारती देहरादूने सह विभाग संयोजक पदम् अलङ्कुर्वाणाः सन्ति। एते महोदयाः सम्पूर्ण जीवनं संस्कृताय एव दत्तवन्तः। एते महोदयाः भारतमातुः सेवार्थं सम्पूर्ण स्वजीवनं समर्पितवन्तः सन्ति तथा च महोदयाः एतावत् विनम्राः सन्ति यत् महोदयं वयं केवलं वाक्पुष्पैः एव महोदयस्य अत्र स्वागतं कुर्वन्तः स्मः। तथा च केवलं वयं एकवारमेव वयं दूरवाणीं कृतवन्तः, महोदयाः कृपया आगच्छन्तु। महोदयाः सा हृदयं महोदय यतोहि महोदय बहु व्यस्ताः अस्ति, अद्यापि महोदय बहु व्यस्ता अस्ति, समयः नास्ति, तथापि महोदयः उक्तवान् अस्तु अहम् आगच्छामि, संस्कृत कार्यम् अस्ति, संस्कृत सेवाय वयं कार्यं कुर्वन्तः स्म, अतः अस्मिन् कार्यक्रमे यदि अहम् आगच्छामि चेत् मम सौभाग्यमिति महोदयाः उक्तवान्। अतः अहम् अस्मिन् कार्यक्रमे तादृश व्यक्तित्वस्य हार्दं स्वागतम् अभिनन्दनं च करोमि। पुनश्च सत्रस्य अस्य सम्पूर्ण यः कार्यक्रमः चलन् अस्ति तस्य सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकाणां मान्य निदेशकानां च विनय श्रीवास्तव महोदयानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। भाषा विभाग उत्तर प्रदेश शासनस्य प्रमुख सचिवः संस्थानस्य प्रभारी अध्यक्षः जितेन्द्र कुमार महोदयानां च अभिनन्दनं च करोमि। पुनश्च संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तादृश योजना सर्वेक्षकस्य श्रीमन्तः भगवान सिंह चौहान महोदयानां च हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखाणां श्रीमन्तः सुदीष्ट कुमार मिश्र महाभागानां च हार्दं स्वागतम् अभिनन्दनं च। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने च निरन्तरं निरतानां प्रशिक्षण समन्वयकानां च श्रीमन्तः धीरज मैठाणी महोदयानां, दिव्यरंजन महोदयानां च, सुश्री राधा शर्मा महोदयानां च इति एतेषां सर्वेषाम् अहं स्वागतं हार्दं स्वागतम् अभिनन्दनं च करोमि। सत्र संचालने सहकृतवतोः पूजा वाजपेयी, विष्णु कुमार पाठकः, शिव प्रताप मिश्र च हार्दं स्वागतम् अभिनन्दनं च करोमि। पुनश्च कार्यक्रमे ये मंगलाचरणं, गीतिकां, प्रतिभा प्रदर्शनम् इति एतेषु ये भागग्रहणं ये केऽपि करिष्यन्ति तेषां शिक्षार्थीनां च अन्येषां ये उपस्थितानां च अस्याः योजनायाः प्राणभूतानां शिक्षार्थीनां च अहं पुनः हार्दं स्वागतम् अभिनन्दनं च करोमि। धन्यवादाः। धन्यवादः महोदयायै। या सर्वेषां स्वागतं कृतवती ताम् अहं स्वागतं करोमि, अभिनन्दनं करोमि। अग्रे अस्मिन् एव क्रमे अस्माकं अनुभवकथनाय
पल्लवी महोदयाम् आकारयामि। पल्लवी महोदया अनुभव कथनं प्रस्तौतु इति। पल्लवी महोदया। सर्वेभ्यो नमो नमः। मम नाम पल्लवी राहुल येल्वे अस्ति। अहं महाराष्ट्रराज्यस्य कल्याणनगरे निवसामि। अहम् उत्तरप्रदेश संस्कृत संस्थानेन आयोजित संस्कृत प्रथमस्तरीय संस्कृत संभाषण शिक्षण कक्षायां पठामि। संस्कृताय सम्बन्धनाय इयं कक्षा बहु सम्यक् अस्ति। इदं कार्यम् अति आवश्यकम् अस्ति। सर्वे शिक्षकाः बहु सरल। मम विश्वासः न आसीत् अहम् इदानीं किञ्चित् संस्कृते वदामि, किन्तु एतत् सत्यम् अस्ति। अहं मित्राणि, संस्कृत भाषा अस्माकं देशस्य प्राचीनतमा भाषा संस्कृत भाषा अस्माकं देशस्य देवभाषा अस्ति। संस्कृते बहु ग्रन्थाः सन्ति, तथैव अपि बहु ज्ञान सन्ति। अतः वदनीयं च। यदि वयं सर्वे किञ्चित् प्रयास कुर्मः तर्हि शीघ्रम् एवं संस्कृतम् आगमिष्यति। धन्यवाद। जयतु संस्कृतं, जयतु भारत। धन्यवादः महोदयायै। अस्मिन् एव क्रमे अनुभवकथनाय संगीता महोदयाम् आह्वयामि। संगीता महोदया अनुभवकथनं प्रस्तौतु इति। नमो नमः। मम ध्वनि श्रूयते? आमाम्। संस्कृतस्य रक्षणाय बद्धपरिकरा वयं संस्कृते प्रवर्धनाय इदं संस्कृतस्य सेवनं मातृसेवा समं तेन सम्भाषणेन वागमातृपूजनम्। नमो नमः सर्वेभ्यः। मम नाम संगीता टेमकर। अहं शिवाजी महाराजस्य महाराष्ट्र राज्ये निवसामि। माननीय मुख्यमंत्री योगी महोदयाय तथा उत्तरप्रदेश संस्कृत संस्थानाय धन्यवाद ददामि, यतोहि ऑनलाइन संस्कृत संभाषण वर्गस्य उपक्रम तथा च तेभ्यं महान् धन्यवादं ददामि यत् ते एतत् कार्यं सर्वेषां कृते निःशुल्कः उपलब्धः कृतवन्तः। संस्कृतशिक्षणे बहु रुचिः आसीत्, किन्तु अहं चिन्तयामि आसं यत् अहं तत् कर्तुं शक्नोमि वा इति। अध्यापकाः अतीव सुष्ठु पाठयन्ति। वयमपि संस्कृतेन वक्तुं शक्नुमः इति विश्वासं दत्तवन्तः। अस्माकं शिक्षकाः बहु सुष्ठु पाठयन्ति। सञ्चारस्य मार्गः अतीव उत्तमः अस्ति। तेषां कक्षायाम् अस्माभिः बहु आनन्दः आगच्छति। महोदय सर्वेभ्यः वक्तुम् अवसरं ददाति। सः अस्मान् लघु लघु वाक्यानि वक्तुं मार्गदर्शनं कुर्वन्ति। अतः अधुना वयं लघु लघु वाक्यानि वक्तुं शक्नुमः। यतः सर्वे शिक्षकाः संस्कृते उच्चशिक्षिताः सन्ति, अतः काचित् शङ्का अपि अस्ति, तर्हि तत्क्षणमेव शङ्का समाधानं कुर्वन्ति। प्रथमस्तरे वयं किं किं पठितवन्तः तस्मिन् विषये किञ्चित् वदामि अहं। परिचय ज्ञातव्यं। मम नाम संगीता। भवतः नाम किं? भवत्याः नाम किं? वर्तमानकालतः भविष्यकालं कथं करणीयम्? एकवचनतः बहुवचनं कथं करणीयं? यथा तथा, यदि तर्हि, अव्ययम्, उपसर्ग, कत्वा प्रत्यय, ल्यप् प्रत्यय, अन्यर् प्रत्यय, विभक्ति अनेकानि विषयानि पठितवन्तः। अस्मिन् वर्गे वयं क्रियापदानि, नामपदानि, सर्वनामपदानि, अतः अधुना वयं लघु लघु वाक्यानि वक्तुं शक्नुमः। अहम् एकं कार्यं करोमि। तत्र अहम् आटोयानेन कार्यालयं गच्छामि। तदा चालकेन सह अहम् अस्माकं संस्कृतभाषायां वक्तुं प्रयत्नं करोमि। सः अपि किञ्चित् ज्ञातुं शक्नोति। केचन शब्दाः संस्कृतेन सन्ति। एतत्तु अस्माकं गुरूणां कृपा अस्ति। ते कियत् गुरून् धन्यवादः करोमि। यदा संस्कृतभाषायाम् अहं सम्भाषणं करोमि तथा बहु आनन्दम् अनुभवामि। अतः भवन्तः सर्वे अपि संस्कृतभाषा
पठन्तु भाषणं कुर्वन्तु आनन्दं स्वीकरन्तु इति मम चिन्तनम् अस्ति। उत्तरप्रदेश संस्कृत संस्थानस्य अस्य उपक्रमः बहु प्रशंसनीयः अस्ति। उत्तरप्रदेश संस्कृत संस्थानाय धन्यवादः ददामि। मह्यं वक्तुम् अवसरं दत्ते धन्यवादः ददामि। नमो नमः। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। जयतु संस्कृतं, जयतु भारतं। धन्यवादः महोदयाय, बहु उत्तमरीत्या भवती अनुभवकथनम् उक्तवती। प्रेरणादायक अनुभव आसीत्। अग्रे अस्मिन्नेव क्रमे हास्यकलकार्थम् अहं गरुडमिश्र महोदयम् आह्वयामि हास्यकलकार्थम्। अस्तु, मम ध्वनिः गच्छति। सर्वेभ्यो नमो नमः। हास्यकलिका। संस्कृते हास्यकलिका। पतिः: त्वं मम चलच्चित्रे कार्यं करिष्यसि? पत्नी: आम्, अवश्यं करणीयं। किमस्ति? पतिः: किमपि विशिष्टं न। त्वं पृष्ठतः आगत्य जले प्रवेशं करिष्यसि। पत्नी: अस्तु, चलच्चित्रस्य नाम किमस्ति? पतिः: गता महिषी नीरे। पत्नी: सा भूभागं क्रोधेन पुनः मधुरशब्दैः उक्तवती, त्वं मम चलच्चित्रे कार्यं करिष्यसि? पतिः: आम्, करणीयं। किमस्ति? पत्नी: गृहं गमनं, तदनन्तरं नद्याः तटे गमनम्, एवम् एव 3-4 करणीयं। पतिः: अस्तु, चलच्चित्रस्य नाम। पत्नी: रजकस्य कुक्कुरः, न गृहस्य न तीरस्य। धन्यवादः। सुन्दरम्, उत्तमम्, अतीव सुन्दरम्। अस्मिन्नेव क्रमे अनुभवकथनाय अहं शैला नम्बियार महोदयम् आह्वयामि। शैला नम्बियार नास्ति वा? आम् महोदय, नमो नमः सर्वेभ्यः। अहं मुम्बै नगरे निवसामि। अहम् उत्तरप्रदेशस्य संस्कृतसंस्थायां इदानीं द्वितीयकक्षायां पठामि। अहं मीना महोदयायाः वर्गे योजनं कृतवती। बहु सम्यक् रीत्या क्षमाशीला अस्ति। सा बहु वारं वारं पृच्छति चेदपि बहु सम्यक् रीत्या पाठयति। अतः 3 अहं कक्षायां योजनं करोमि। बहु आनन्दम् अनुभवामि। संस्कृतभाषा मह्यं रोचते। जयतु भारतं, जयतु संस्कृतं। धन्यवादः महोदयाय। अस्मिन्नेव क्रमे अग्रे संस्कृतगीतायै सरिता शुक्ला महोदयाम् आह्वयामि। सरिता शुक्ला महोदय। नमो नमः सर्वेभ्यः, नमो नमः। अयि जननी भाषा सुसंस्कृत, सुरभाषा श्रित श्रुतिपुराणम्। अयि जननी भाषा सुसंस्कृत, सुरभाषा श्रुतिपुराणम्। सम्प्रति काले तव हे जननी, सम्प्रति काले तव हे जननी। जरा पुरातन भामन भुवनी, जरा पुरातन भामन भुवनी। तो कुछ अस्ति जे कुछ
मानो पोषित तव वैधेयम् मानो पोषित तव वैधेयम् लौकिक वैदिक शिष्टाचारम् लौकिक वैदिक शिष्टाचारम् त्रयमुनिकृत्य परमपुनीतम् त्रयमुनिकृत्य परमपुनीतम् अयि जननी भाषासु संस्कृत सुरभाषासित श्रुतिपुराणम् सुरभाषासित श्रुतिपुराण वाल्मीकि आदौ रामायण वाल्मीकि आदौ रामायण राम कथा कृति सुभग रसालम् राम कथा कृति सुभग रसालम् वेद व्यासी मुनियाणम् वेद व्यास मुनि वेद पुराणम् भट्टी भासो भार विभूतम् भट्टी भासो भार विभूतम् अयि जननी भाषासु संस्कृत सुरभाषासित श्रुतिपुराणम् सुरभाषासित श्रुतिपुराणम् राजा भर्तृ नीति पुनीतम् राजा भर्तृ नीति पुनीतम् यो वैराग्यति सतकमरचितम् यो वैराग्यति सतकमरचितम् रस सिंगारे तथा उपगीतम् रस सिंगारे तथा उपगीतम् परम पदं खलु संस्कृत दत्तम् परम पदं खलु संस्कृत दत्तम् साशु संस्कृते सुरभाषाश्रित श्रुतिपुराणम् सुरभाषासित श्रुतिपुराणम् बाणो अच्छिष्टं जगतं सर्वे बाणो अच्छिष्टं जगतं सर्वे तद्धो वैचित्रम् भाषा वेदं भेदं सर्वे भाषा वेदं भेदं सर्वे षड्रस शास्त्रे वियाङ्गमुख्यम् षड्रस शास्त्रे वियाङ्गमुख्यम् अयि जननी भाषासु संस्कृत सुरभाषासित श्रुतिपुराणम् सुरभाषा श्रुतिपुराणम् उपनिषद अरण्यक ब्रह्माण्ड उपनिषद अरण्यक ब्राह्मण
भाकं ग्रन्थं रचितं भाति अनेकं ग्रन्थं रचितं महाभारत काव्यविशिष्टं महाभारत काव्यविशिष्टं पठतु चलतु वै संस्कृतगीतम् संस्कृतगीतम् अयि जननी भाषासु संस्कृत अयि जननी भाषासु संस्कृत सुरभाषासित श्रुतिपुराणं सुरभाषासित श्रुतिपुराणं सुरभाषासित श्रुतिपुराण। धन्यवाद महोदय। धन्यवादाः महोदयाय। बहु उत्तमरीत्या भवती संस्कृतगीतं गीतवती, अतः पुनरेकवारं धन्यवादाः। अस्मिन्नेव क्रमे यस्य वयं प्रतीक्षारताः स्मः सः समयः आगतम्, अतः वासो यस्य समस्तजीवननिधौ रत्नाकरे भूषणं यस्यास्ते हृदकौस्तुभं सुविमलं यस्यास्ति लक्ष्मीर्वसे वाणी यस्य मुखारविन्दं नन्दः सदा वन्दते तस्मै लोकविभूषणाय भवते किं देयमस्मद्विधे। अस्मिन् कार्यक्रमे महता सौभाग्येन समायाता संस्कृतपरं विद्वान् आदरणीयः डॉक्टर नवीन जसोला महोदयाः अस्मन् मध्ये विराजमानाः सन्ति। एते महोदयाः एसोसिएट प्रोफेसर विभागः आयुर्वेद संहिता सिद्धांत एवं संस्कृत विभागः हिमालयीय आयुर्वेद मेडिकल कॉलेज देहरादूनम् उत्तराखंड राज्ये विराजमानाः सन्ति। महोदयं निवेदयामि, महोदय स्ववचोभिः अस्मान् सर्वेषां चिन्तयन्तु इति सिंचयन्तु इति। आदरणीयाः डॉक्टर नवीन जसोला महोदयाय। हरि ओम्। ध्वनिः आगच्छति तत्र? आगच्छति महोदयाय। स्पष्टतया आगच्छति। वीडियो उद्घाटनेन कदाचित् मन्ये नेटवर्क् बाधा भवति, अतः समये यदि अवसरः प्राप्यते अहम् उद्घाटयामि, नो चेत् अस्तु अनुकूलं जाति। अस्तु। स्मृता वितरुणा तपं करुणया हरन्ति नृणां भङ्गुरतनुत्विषां बलयिता शतैर्विद्युताम् कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। शारदा शारदाम्बोज वदना वदनाम्बुजे सर्वदा सर्वदा अस्माकं सन्निधिं क्रियात्। उत्तर प्रदेश संस्कृत संस्थानस्य सद्यस्क संस्कृत भाषा शिक्षण कक्षान्तर्गतं प्रेरणा सत्रेस्मिन् आभासिक माध्यमेन युक्ताः अस्य उत्तमस्य प्रकल्पस्य संयोजकाः शिक्षकाः प्रशिक्षकाः तत्र वैशिष्ट्येन नामग्रहणम् अवश्यं करोमि
ये अहर्निशं संस्कृतं सेवायां तत्पराः तादृशाः अस्यैव संस्थानस्य निदेशकाः श्रीमन्तः डॉक्टर विनय श्रीवास्तव महोदयाः अन्ये च ये प्रतिदिनम् अहर्निशं स्वकीयम् अमूल्यं समयं निष्कास्य छात्रं पाठयन्तः तादृशाः संयोजकभूताः अत्र वैशिष्ट्येन तत्र पूजा भगिनी पूजा वाजपेयी मीना कुमारी भगिनी श्रीमन्तः विष्णुपाठकः पुनः शिवप्रतापमिश्र महोदयः अन्ते च अस्मिन् प्रकल्पे अद्यतने कार्यक्रमे ये अस्य कार्यक्रमस्य आधारभूताः ये छात्ररूपेण वस्तुतः विविधेभ्यः प्रान्तेभ्यः राज्येभ्यः अत्र युक्ताः सन्ति। अहं पश्यन् आसं शृण्वन् आसं यत् कियत् सुन्दरं रूपेण अत्र कियत् भावेन मनोभावेन अत्र संस्कृतस्य प्रचारः प्रसारः भवति। तादृशाः आधारभूताः अस्माकं भवतां छात्ररूपेण ये युक्ताः संस्कृतं पिपठिष्यवाः ते महद हर्षस्य विषयोऽयं वर्तते। अद्य संस्कृत भाषा शिक्षण कक्षान्तर्गतं प्रेरणासत्रम् इदम् अहं तु आदौ सर्वप्रथम संयोजकान् अत्यन्तः मम प्रियः वर्तते सोऽपि अत्र युक्तः वर्तते नाम तस्य डॉक्टर धीरज मैथाणी सोऽपि अत्र व्यवस्था प्रमुखः वर्तते तमपि अहं धन्यवादं निवेदयामि। पुनः अन्येपि ये शिक्षकाः सन्ति तानपि अहं सादरम् अभिनन्द्य अग्रे किञ्चित् संस्कृतविषये अहं वच्मि अनन्तरं भवतामेव सर्वम् अत्र भविष्यति। संस्कृतं यथा हि अत्र छात्राः पठन्ति संस्कृतं सम्भाषण माध्यमेन संस्कृतं संस्कृत विषये बहु किमपि भवद्भिः पठितं स्यात्। संस्कृतं किं संस्कृते किं किं वर्तते संस्कृतं किमर्थम् इति वयं पठामः। संस्कृतविषये तस्य स्वरूपविषये तस्य वाङ्मविषये नाधिकम् अत्र वच्मि तथापि समासेन तत्र अहं ब्रवीमि। यथा हि भवन्तः जानन्ति संस्कृतस्य जगति यत् वाङ्मय वर्तते तद् बहु विशालं वर्तते। संस्कृते नाम केवलं अद्यतनीय यथा वयं संस्कृतं रूपं पठामः तथा संस्कृते अस्माकं वेदाः शास्त्राणि पुराणानि काव्यानि महाकाव्यानि अन्यानि अपि शास्त्राणि संस्कृते एव सन्ति। नाम संस्कृतं संभाषणं यद् वर्तते वस्तुतः इदम् आद्यं सोपानं वर्तते संस्कार सोपानम्। आदौ भाषायाः कृते बौद्धिक संस्कारः आवश्यकः भवति। नाम संस्काराणाम् अर्जनादेव पुनः संस्कृतं। संस्कृतस्य ज्ञानं यदा भवति तदा शास्त्राणां ज्ञानाय शास्त्रविज्ञानाय संस्कृतस्य ज्ञानम् अत्यन्तम् आवश्यकं भवति। यथा हि भवन्तः अत्र परस्परं पठन्ति एव कियत् परिश्रमेण शिक्षकाः पाठयन्ति। पश्यन्तु
संस्कृत संभाषण शिबिर माध्यमेन आभासिक पटले अधुना पठन्ति। आदौ किं कुर्वन्ति पठनावसरे? भाषा पठनावसरे आद्यं सोपानपठनं, पुनः भाषणं, पुनः पठनम्, अन्ते च लेखनम् इति 4 सोपानानि क्रमेण भवन्ति। यावत् ध्यानेन श्रवणं तावदेव संभाषणं भवितुं शक्यते। तदा अनन्तरं भाषायाः अन्यानि अपि सोपानि सरली भवन्ति। भाषा विषये भाष्यते यावत् नाम यदा वयं व्यवहारे संस्कृतस्य भाषणं कुर्मः, यत्र कुत्रापि वयं स्मः, यदि कश्चन छात्रः अस्ति सः छात्ररूपेण संस्कृतं व्यवह्रियेत्, स व्यवहारं कुर्यात्। शिक्षकः अस्ति संस्कृतेन व्यवहारः कुर्यात्। कश्चन आचार्यः अस्ति सः संस्कृतेन व्यवहारं कुर्यात्। एवं क्रमेण भाषणं पठनं लेखनं माध्यमेन वयं संस्कृतं ज्ञातुं शक्नुमः। क्वचित् संस्कृतसम्भाषणेन अस्माकम् आत्मविकासः अपि भवति, व्यवहारपरिवर्तनमपि भवति। पुनः एकं विशिष्टम् अहं वदामि, परम्पराणां संरक्षणमपि भाषा ज्ञानेन भवति। आदौ व्यवहार भाषा अपेक्षते, पुनः तेषु प्रवेशाय, शास्त्राणां प्रवेशाय अथवा व्यवहार भाषा आवश्यकी। यथा भवत्यश्च अत्र पठन्ति एव, नाम आदौ व्यवहारिकरूपेण वयं भाषां जानीमः। यथा आङ्ग्लीयाः भवन्ति, आङ्ग्लीयाः नाम ये साक्षात् आङ्ग्लविषयं पठन्ति ते आदौ आङ्ग्लया व्यवहरन्ति, तदनन्तरम् आङ्ग्लग्रन्थान् पठन्ति। वयं संस्कृतं व्यवहारे अनुपयुज्य साक्षात् शास्त्रेषु प्रविशामः, तदा काठिन्यम् अनुभवामः। ओहो, इयम् अत्यन्ता कठिना भाषा वर्तते। तन्निवारणाय अनिवार्यं साधनमस्ति संस्कृतसम्भाषणम्। अतः मया उच्यते, अहं ब्रवीमि, परम्पराणां संरक्षणं भाषया एव भवति। परम्परा नाम अस्माकं संस्कृतस्य साहित्यस्य बृहती परम्परा वर्तते, अतीव सुदीर्घा परम्परा वर्तते। तस्यां परम्परायाम् अनेकानि शास्त्राणि सन्ति। पश्यन्तु, वेदाः सन्ति, वेदानां भाषा का? संस्कृतं। पुराणानि सन्ति, तेषां भाषा का? संस्कृतम्। अन्येपि प्राचीन यानि शास्त्राणि सन्ति, तानि सर्वाणि अपि शास्त्राणि संस्कृतभाषायामेव सन्ति। अधुनापि संस्कृतज्ञाः लेखकाः संस्कृते लिखन्ति। कथं तेषां भाषाज्ञानं भवितुं शक्यते? आदौ व्यवहारे संस्कृतम् आगच्छेत्, पुनः अनन्तरं भाषायां शास्त्रेषु प्रवेशः भवितुं शक्यते। शास्त्राणां रक्षणमपि भवितुं शक्यते। विज्ञानयुगे तु संस्कृतस्य अत्यन्तं महत्त्वं वर्तते। पश्यन्तु, सङ्गणकस्य कृते वदन्ति संस्कृतम् अत्यन्तम् अनुकूलं वर्तते। नाम उपयुक्ता भाषा यदि वर्तते तत् संस्कृतमेव। अतः विज्ञानयुगेपि संस्कृतस्य अत्यन्तं महत्त्वं वर्तते। पुनः भाषा प्रगति यदि इच्छन्ति तर्हि भाषा प्रगत्यै नाम ऊर्ध्वगति। अहं भाषां जानामि इति वाक्यं यदि कश्चन वदति, तस्य कथं ऊर्ध्वगति शक्यते? एतानि 4 सोपानि क्रमेण एव, नाम श्रवणं,
भाषणं पठनं लेखनम् अनया पद्धत्या अनुकर्तारः कुत्र सन्ति? ये संस्कृत माध्यमेन संस्कृतं पाठयन्ति ते एव। पुनः लोक व्यवहार ज्ञानाय अपि संस्कृतम् अत्यन्तम् अनिवार्यं भवति। तथा च श्रवण संस्कार विषये अहं ब्रवीमि। संस्कृतस्य अभ्यासः मातृभाषायाः अभ्यासः एव न भवति। न गृहे तादृशं वातावरणं, न विद्यालये, न वा समाजे। अतः मातृभाषाया एव संस्कृतभाषायाः अभ्यासः न शक्यः इति केचन वदन्ति। विनायासेन अपि संस्कृतम् अध्येतुं शक्यते। तत्कृते सरल संभाषण विधिः अनिवार्या। सरल संभाषण विधि एव अनुसर्तव्या। विश्वे यत्र कुत्रापि पश्यामः चेत् ज्ञायते यत् सर्वस्याः अपि भाषायाः पठनावसरे तया भाषया संभाषणं कथम् इत्यपि पाठयन्ति। कश्चन पृच्छेत् ताभिः भाषाभिः तावद् व्यवहारस्य आवश्यकता भवति यत्र भाषाभ्यासस्य लक्ष्येषु संभाषणमपि मुख्यं लक्ष्यम्। अतः अत्र संभाषणं वयं पठामः, शिक्षकाश्च पाठयन्ति। संस्कृत विषये तु संस्कृतेन व्यवहारस्य आवश्यकता न भवति। वाङ्मयस्यावगमनं केवलं लक्ष्यम्। अतः संस्कृत संभाषण पठनस्य का आवश्यकता इति भाषा न केवलम् अवगन्तुं पाठयितुम् अपितु तस्याः प्रयोगकरणमपि अस्माभिः शिक्षणीयं, पठनीयं, पाठनीयम् इति भाषाशिक्षणविदाः वदन्ति। तथापि संभाषण उद्देशेन केवलं संभाषण पाठनं न, भाषाशिक्षणस्य सरलविधिरूपेण संभाषण माध्यमेन पाठनं करणीयं भवति। संभाषणद्वारा भाषाभ्यासेन विना भाषा स्वाधीना न भवति, कर्गता न भवति। अतः सहजता न आयाति इत्यहं मन्ये। एवं भाषणेन न अपितु संभाषणे यथा वयं चिन्तयामः, भाषणं नाम कमपि विषयमादाय वयं कण्ठस्थीकरणं कुर्मः, तत्र सम्भाषयामः। किञ्च व्यवहारिकरूपेण वयं संभाषणं कुर्मः न वा इति वयम् आत्ममूल्याङ्कनं स्वयमेव कुर्मः। यथा हि संस्कृतं निर्जीवा भाषा, निर्जीवम् इति आक्षेपः अस्ति। यदि आङ्ग्लेयानां सृष्टिः, तथापि नाम आङ्ग्लेयानां नाम ये आङ्ग्लजनाः सन्ति, संस्कृतेतरजनाः सन्ति, तेषाम् इति मतिः। अस्माभिः तद्विषये गम्भीरतया चिन्तनीयम्। वयं संस्कृतं जीवति इति संस्कृताभिमानेन प्रतिपादयितुं, प्रमाणीकर्तुं बहूनि निदर्शनानि दद्मः। यथा पाठशालासु, शास्त्रचर्चासु, सभा सम्मेलनेषु संस्कृते व्यवहारः भवति। संस्कृतेन आकाशवाणी, दूरदर्शन वार्तासु संस्कृतं श्रूयते। सर्वभारतीयभाषासु अधिकाः शब्दाः संस्कृतशब्दाः इत्यादि रूपेण वयं समर्थयामः। भाषाविज्ञानस्य मतानुसारं तु यया भाषया क्रीडितुं शिशवः न सन्ति सा भाषा निर्जीवा इति वदन्ति। तल्लक्षणानुसारम् अद्य देशे कति संस्कृतभाषिणः शिशवः सन्ति? एकं क्षणम्।
क्षम्यताम् नाम ध्वनि आगच्छति मध्ये कस्यचित् दूरवाणी आगता आसीत् जी आगच्छति महोदय जी, अस्तु नाम तावत् अधिकं तु न ब्रवीमि तथापि केचन अत्र बिन्दवः सन्ति तानेव अत्र अहं प्रकटीकरोमि संस्कृतस्य प्रचारस्य प्रसारस्य केचन उपायाः तेषु उपायेषु अयं वस्तुतः उत्तमः प्रचारोपायः वर्तते नाम संस्कृतसम्भाषणान्दोलनं संस्कृतसम्भाषण आन्दोलनस्य कार्यकर्तारः देशे देशे बहुत्र कार्यक्रमं कुर्वन्ति महानगरेषु नगरेषु बहुत्र एतादृशानां कार्यक्रमाणाम् आयोजनं कुर्वन्ति तेन माध्यमेन संस्कृतस्य प्रचारः प्रसारः भवति वस्तुतः भाषणं सम्भाषणम् इति शब्दं वारंवारम् आगच्छति भाषणे भवति एकं विशिष्टं चैतन्यं भाषणे काचित् शक्तिः भवति या च लिखितरूपे न भवति यदि भाषयामः वयं व्यवहारिकरूपेण तत्र काचित् विशिष्टा शक्तिः सम्भाषण श्रवणेन सम्भाषणेन वा जनेषु छात्रेषु परस्पर उत्साह निर्माणम् अपि भवति चैतन्य निर्माणम् अपि भवति इति विदुषाम् अनुभवः वर्तते वस्तुतः किञ्च संस्कृत संभाषणेन जनेषु संस्कृत विषयकम् अभिमुखी कर्तुं निर्मितं भवति श्रवण संस्कारेण आत्मीयता निर्मिता भवति रुचिः जागर्ति नाम यया भाषया वयं व्यवहारं कुर्मः तां भाषां प्रति वस्तुतः अस्माकं रुचिः जागर्ति रुचि प्रकटी भवति सरलतायाः अनुभवेन अहमपि पाठयितुं शक्नोमि इति दृढः विश्वासः भवति संस्कृतविषयकाः मानसिकाः अवरोधाः अपि नष्टाः भवन्ति क्वचित् अहम् आदौ एव उक्तवान् स्वाभिमानस्य आत्मविकासस्य अपि अवसरः संस्कृत सम्भाषणेन एव भवति संस्कृतभाषा भारतस्य सांस्कृतिकी भाषा इति नाम संस्कृतभाषायाः भारतं विश्वगुरु आसीत् इति अधुनापि भवति संस्कृतवाङ्मये एव भारतीय ज्ञानस्य भण्डारः भारतीय गरिमा च अस्ति इत्यादिभिः कारणे संस्कृतभाषया सह राष्ट्रीय स्वाभिमानस्य सम्बन्धः अपि भवति अतः एव सत्यमेव जयते योगक्षेमं वहाम्यहं यत्र विश्वं भवत्येकनीडं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः विश्वानि देव सवितर्दुरितानि पराशुभ भद्रं तन्नाशुभ पुमान् सं परिपातु विश्वतः इत्यादीनि बहूनि उदाहरणानि सन्ति यत्र राष्ट्रीय स्वाभिमानस्य सम्बन्धस्य दिग्दर्शनं भवति एव इत्यादि रूपेण सर्वत्र प्रतिपादितं भवति पुनरुज्जीवनं दैनन्दिन जीवनस्य सर्वेषु क्षेत्रेषु यदा संस्कृतव्यवहारः क्रियते तदा किं तदा बहूनां भावानां प्रकाशनाय बहुविधानां शब्दानाम् आवश्यकता भवति अद्यतनानां यथा वस्तूनि सन्ति तेषां वस्तूनां संस्कृत नामानि आवश्यकानि भवन्ति एतादृश संदर्भे एव प्राचीनशब्दानां पुनः प्रकाशनं भवति अपि च नूतनशब्दानां निर्माणमपि भवति न केवलं शब्दस्तरे अपि तु वाक्यस्तरे अपि चिन्तनं भवति एतेन भाषा विकासः अपि भवति वर्तमानविचाराः आधुनिकविषयाः संस्कृते अपि प्रकटिताः भवन्ति पुनः अधुना संस्कृते अपि समकालिकं साहित्यं निर्मीयते तेन च संस्कृतत्वं सम्पद्यते एवं
संस्कृत संभाषणेन संस्कृत भाषायाः संस्कृत वाङ्मय च अपि उभयो विकासः भवति इति मम अभिप्रायः, विदुषामपि अभिप्रायः अस्ति। मन्ये महोदय, अहम् अधिकं समयं तु न स्वीकृतवान्। न महोदय। अस्तु, तर्हि अधिकं तु न। अहं तु एतदेव वक्तुं शक्नोमि यत् अत्र ये केचन युक्ताः सन्ति छात्ररूपेण, ते सगौरवं स्वाभिमानेन संस्कृतं वदन्तु, संस्कृतं पठन्तु, जीवने व्यवहरन्तु, व्यक्तित्व निर्माणस्य पुनः आत्मविकासस्य लोकहितस्य मार्गं प्रशस्तीकुर्वन्तु इति कदाचित् मया अपि चिन्तितं, लिखितम् आसीत्। मनसा च वाचा कर्मणा कुर्वन्तु इह सम्भाषणं सरलं च मधुरं सुप्रियं भाषासु रम्यं संस्कृतम् इति अहं कदाचित् लिखन् आसम् कवितासु। तत्र मया कश्चन पङ्क्तयः लिखिताः आसन्, तासु एव एका पङ्क्ति अत्र मया उक्ता। अधिकं वस्तुतः मम अपि क्वचित् गन्तव्यम्। अस्माकं छात्राः केचन अधिकारिणः अधः प्रतीक्षारताः सन्ति। न अधिकं उक्त्वा अहम् अन्तः पुनः अत्र ये युक्ताः संयोजकाः, शिक्षकाः, प्रशिक्षकाः, तेषां सर्वेषां धन्यवादं व्याहृत्य पुनः तेषां वैशिष्ट्येन ये अत्र पूर्ण सर्वस्वम् अग्रे दास्यन्ति ते वस्तुतः धन्यवादार्हः। अधिकं न उक्त्वा स्वकीयां वाचम् अत्रैव विरमामि। धन्यवादः। वैशिष्ट्येन उत्तरप्रदेश संस्कृत संस्थानस्य अयं प्रकल्पः वस्तुतः अभिनन्दनार्हः। धन्यवादार्हः। सर्वान् प्रणम्य अहं विरमामि। नमो नमः। धन्यवादः महोदयाय। बहु उत्तमरीत्या अति सुमधुरवाण्या सरलेन भाषणेन वयं कल्पना एव कर्तुं न शक्नुमः यत् अति लघुसमयेन बहु उत्तमवार्ता उक्तवन्तः। अतः पुनरेकवारं धन्यवादः। यथा संस्कृते एव सर्वं सन्ति, समाजे गृहे आदि सभायां यत्र सन्ति तत्र संस्कृत एव वाङ्मयम् एव। अतः पुनरेकवारं धन्यवादः महोदयाय। अग्रे धन्यवाद ज्ञापनाय अहं शिवप्रताप महोदयम् आकारयामि। शिवप्रताप महोदय धन्यवादं प्रस्तौतु। मम ध्वनि हरि ओम हरि ओम। अस्तु ध्वनि आयाति महोदय? आयाति, श्रूयते। पृक्तो वा प्रतः पितृभ्यो नमो। हरि ओम। उत्तर प्रदेश संस्कृत संस्थाने पाठ्यक्रम निर्माणायाः संचालितं द्वितीय शिक्षणेन क्रियते। आयोजिते कार्यक्रमेऽस्मिन् तां सर्वेपि हार्दं स्वागतम् अभिनन्दनं च। कश्चित् समुपासकाः अस्मिन् मध्ये आगताः येन वचोभिः संस्कृतामृत जलेन वयं सर्वे अभिसिञ्चिताः, प्रसन्नाः, गद्गदाः। एवं तावदहं सह आचार्य सिद्धांत विभाग
हिमालय विश्वविद्यालय देहरादूनतः समुपस्थिताः श्रीमन्तः डॉक्टर नवीन जशोला महोदयाः अस्माकं मार्गदर्शनं कृतवन्तः। तस्मै संस्कृत समुपासिकाय महोदयाय हार्दं धन्यवादं विज्ञापयामि। सत्रस्य आत्म संरक्षकाय माननीय निदेशकाय श्रीमान विनय श्रीवास्तव महोदयाय हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः याः पर्यवेक्षणं करोति तस्यै योजना सर्वेक्षिकायै हार्दं धन्यवादं विज्ञापयामि। समग्र शिक्षण येषां नेतृत्वे सम्पद्यते तादृश प्रशिक्षण वशिष्ठ कुमार मिश्र महाभागाय हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबंधने प्रशिक्षण प्रबंधनेन च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयके मैदान महोदय श्री दिव्यरंजन महोदय सुश्री राधा शर्मा एतेभ्यः हार्दं धन्यवादः। सत्यम विष्णु कुमार महोदय आत्मीय प्रशिक्षक बांधवेभ्यः भगिनेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे ये प्रदर्शनं येषु भागग्रहणं ये कृतं तेभ्यः शिक्षार्थिभ्यः अत्र योजनायाः अस्याः प्राणभूतानां शिक्षार्थिभ्यः अन्येभ्यः समुपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः सामाजिक संस्कृतानुरागिभ्यः च हार्दं धन्यवादं विज्ञापयामि। सादरं सर्वेभ्यः तावत् मौनं पुनरेकवारं धन्यवादं सादरं नमस्कारः। धन्यवादः जा भगिनी अस्तु अस्तु जी धन्यवादः महोदयाय। यः सर्वेषां कृते धन्यवादं दत्तवान् तस्य कृते अहं धन्यवादं वितनोमि। अग्रे कार्यक्रमस्य समापनाय शान्तिमन्त्राय अहं पूजा वाजपेयी महोदयम् आकारयामि। महोदय शान्तिमन्त्रं कृत्वा कक्षायाः समापनं करोतु इति सत्रस्य। अस्तु धन्यवादः। मम ध्वनिः आयाति? अस्तु। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी सत्यशील सौंदर्य समीरा ज्ञानगिरा गतिसारा कल कल छल छल प्रवहत निशि निशि पावन संस्कृत धारा पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात्। ओम शांति शांति शांति। नमस्कारः धन्यवादः। धन्यवादः सर्वेभ्यः। सर्वेभ्यो नमो नमः धन्यवादः। धन्यवाद बहुत। नमो नमः सर्वेभ्यो। धन्यवादः महोदय। धन्यवाद सर्वेभ्यो। सर्वेभ्यो नमस्कारः धन्यवादाः। नमो नमः सर्वेभ्यः। धन्यवाद मैम। नमो नमः महोदय। धन्यवाद। नमो नमः।